ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः वरवरद सर्वजनमे वशमानय स्वाहा। ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः शिवशक्त्यैकरूपिण्ये ओम नमः शिवाय। ओम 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 श्री गुरुभ्यो नमः। मोगिलचर्ल वेणुगोपाल दत्तात्रेय नमः। ओम श्री महालक्ष्मी देवताय नमः। ओम महालक्ष्मी देवताय नमः। ओम लक्ष्मी देवाय नमः। ओम कमलादेव्यै नमः। कमला स्तोत्रम। सर्ववेदागमज्ञानपारगां परमेश्वरीं दुष्टकष्टप्रदां वन्दे कमलामिषसिद्धिदां निधीनां स्वामिनीं नित्यां विष्णुवक्षस्थलस्थितां शिष्टसौख्यप्रदां वन्दे कमलामिष्टदेवतां सर्ववेदागमज्ञानपारगां परमेश्वरीं दुष्टकष्टप्रदां वन्दे कमलामिष्टसिद्धिदां निधीनां स्वामिनीं नित्यां विष्णुवक्षस्थलस्थितां शिष्टसौख्यप्रदां वन्दे कमलामिष्टदेवतां भक्तिसाध्यां भवाराध्यामक्षयां धनदायिनीं सुरासुरानतां वन्दे कमलां सुन्दराननं शेषनागेशयानस्य दयितां जगतां पते क्षीराब्धितनयां वन्दे कमलां श्रीहरिप्रियां भक्तहृद्वोममध्यस्थां सिद्धिबुद्धिदायिनीं विष्णुहृन्मन्दिरं वन्दे कमलामिन्दिरां रमां कमला पंचकस्तोत्रराजो नित्यं हि पठ्यतां सुजनैर्विष्णुभक्तैश्च भक्तिज्ञानधनाप्तये श्रीकमलादेवतायै नमः। ॐ कमलादेवतायै नमः। हरिप्रिया स्तोत्रम्। त्रिलोकजननीं देवीं सुराजितपदद्वयां मातरं सर्वजन्तूनां भजे नित्यं हरिप्रियां प्रत्यक्षसिद्धिदां रम्यामाद्यां चन्द्रसहोदरीं दयाशीलां महामायां भजे नित्यं हरिप्रियां इंदिरामिन्द्रपूज्याञ्च शरच्चन्द्रसमाननां मन्त्ररूपां महेशानीं भजे नित्यं हरिप्रियां क्षीराब्धितनयां पुण्यां स्वप्रकाशस्वरूपिणीं इन्दीवरासनां शुद्धां भजे नित्यं हरिप्रियां सर्वतीर्थस्थितां धात्रीं भवबन्धविमोचनीं नित्यानन्दं महाविद्यां भजे नित्यं हरिप्रियां स्वर्णवर्णसुवस्त्राञ्च रत्नग्रैवेयभूषणां ध्यानयोगादिगम्याञ्च भजे नित्यं हरिप्रियां सामगानप्रियां श्रेष्ठां सूर्यचन्द्रसुलोचनां नारायणीं श्रियं पद्मां भजे नित्यं हरिप्रियां वैकुण्ठे राजमानं च सर्वशास्त्रविचक्षणां निर्गुणां निर्मलां नित्यां भजे नित्यं हरिप्रियां धनदां भक्तचित्तस्था सर्वकाम्यप्रदायिनीं बिन्दुनादकलातीतां भजे नित्यं हरिप्रियां शान्तरूपां विशालाक्षीं सर्वदेव नमस्कृतां सर्वावस्थाविनिर्मुक्तां भजे नित्यं हरिप्रियां स्तोत्रमेतत्प्रभाते यः पठेत् भक्त्या युतो नरः सधनं कीर्तिमाप्नोति विष्णुभक्तिं च विन्दते इति श्रीहरिप्रिया स्तोत्रं सम्पूर्णम्। ॐ श्रीमहालक्ष्मीदेव्यै नमः। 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 ॐ हिरण्मयी स्तोत्रम्। ॐ क्षीरसिन्धुसुतां देवीं कोट्यादित्यसमप्रभां
हिरण्मये नमस्यामि लक्ष्मीं मन्मातरं श्रियं क्षीरसिन्धुसुतां देवीं कोट्यादित्यसमप्रभां हिरण्मयीं नमस्यामि लक्ष्मीं मन्मातरं श्रियं वरदां धनधां नन्द्यां प्रकाशत्कनकस्रजां हिरण्मयीं नमस्यामि लक्ष्मीं मन्मातरं श्रियम् आद्यन्तरहितां नित्यां श्रीहरे उरसि स्थितां हिरण्मयीं नमस्यामि लक्ष्मीं मन्मातरं श्रियम् पद्मासनसमासीनां पद्मनाभसधर्मिणीं हिरण्मयीं नमस्यामि लक्ष्मीं मन्मातरं श्रियम् देवी दानवगन्धर्वा सेवितां सेवकाश्रयां हिरण्मयीं नमस्यामि लक्ष्मीं मन्मातरं श्रियं हिरण्मय्यानुतिं नित्यं यः पठत्ययत्नतः प्राप्नोति प्रभुतां प्रीतिं धनं मानं जनो ध्रुवम् इति श्रीहिरण्मयी स्तोत्रं सम्पूर्णम्। ॐ लक्ष्मीदेव्यै नमः। ॐ लक्ष्मीदेव्यै नमः। ॐ लक्ष्मीदेव्यै नमः। शुभं भूयात्। लोका समस्ता सुखिनो भवन्तु। लोका समस्ता सुखिनो भवन्तु। लोका समस्ता सुखिनो भवन्तु। ओम शांति शांति शांति। स्वस्ति।